ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 22 श्लोका 9। नृणाम् अबुद्ध्या अपि नृणाम् अबुद्ध्या अपि नृणामबुद्ध्यापि नृणामबुद्ध्यापि मुकुन्दकीर्तनं मुकुन्दकीर्तनं नृणामबुद्ध्यापि मुकुन्दकीर्तनं नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहति अघ औघान् दहति अघ औघान् दहत्यघौघान् दहत्यघौघान् महिमास्य तादृशः महिमा अस्य तादृशः महिमास्य तादृशः महिमास्य तादृशः दहत्यघौघान् महिमात्य तादृशः दहत्यघौघान् महिमास्य तादृशः नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथा अग्निः एधांसि यथा अग्निः एधांसि यथाग्निरेधांसि यथाग्निरेधांसि यथा औषधं गदान् यथा औषधं गदान् यथौषधं गदान् यथौषधं गदान् यथाग्निरेधांसि यथौषधं गदान् यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे यथाग्निरेधांसि यशौधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे नृणामबुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे।